गतकक्षायां वयम् अम्भोजिनी अभूत् क्षान्तिश्चेत् कवचेन किम् किमरिभिः किं क्रोधोऽस्ति चेत् देहिनाम्। अस्तु, इदानीं कश्चन मत्ताकं वदति, कापि सज्जाति कृपया अन्म्यूट् करोतु। क्षान्तिश्चेत् कवचेन किं किमरिभिः क्रोधोऽस्ति चेत् देहिनाम्। ज्ञातिश्चेदनलेन किं यदि सुहृत्। दिव्यौषधिः किं फलम्। किं सर्पैर्यदि दुर्जनाः किमुधनैः। वृद्ध्यानवद्यायदि बुद्ध्यानवद्यायदि बुद्ध्यानवद्यायदि वीराजेत् किमुभू वीराजेत् किमुभूषणैः सुकविता वीराजेत् कमुभूषणैः सुकविता किमुभूषणैः किमुभूषणैः सुकविता सुकविता यद्यस्ति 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 राज्येन किम् यद्यस्ति राज्येन किम्। अत्र श्लोकेन एतत्तु ज्ञातुं शक्नुमः यत् एतदस्ति चेत् एतस्य अवकाशः नास्ति इति अत्र सः कविः वदति। सर्वत्रापि किम् इति शब्दं वयं पश्यामः। अत्र कतिवारं किं किमु इति शब्दानां प्रयोगः अस्ति इत्युक्ते यथा अहं जाने अष्टवारं स्यात्। सत्यं वा? कोऽपि वा गणयतु, अत्र किम् अस्ति द्वितीयम्, अत्र तृतीयम्, अत्र किम् इति चतुर्थं, पञ्चमं, षष्ठं, सप्तमम्, अष्टमम्, अन्तिमम्। कवेः आशयः कथं वर्तते इति वक्तुं वयम् एतस्मिन् विषये किञ्चिदिव ज्ञातुं प्रयत्नं कुर्मः। रचनसन्दर्भे कवेः भावाः कथं कार्यं कुर्वन्ति इति अत्र विचारः। एतेन किम् इति यदा वदति सः, तस्य मनसि स्पष्टता तु वर्तते एव। एतेन किमपि नास्ति, एतेन किमपि न भवति, एतेन उपयोगः नास्ति इति सर्वमपि तस्य मनसि आसीदेव इति। एकैकमपि किञ्चिदिव द्रष्टुं प्रयत्नं कुर्मः। तेन प्रायः कदाचित् अस्माकं मनसि केचन भावनाः जागृताः भवेयुः। प्रथमं नाम क्षान्तिः। क्षान्तिः नाम क्षमा। तस्मात् पूर्वं किञ्चिदिव व्याकरणं पश्यामः। कोऽपि वा कापि वा अन्म्यूट् कृत्वा यावच्छक्यं शब्दानां रूपाणि वक्तुं प्रयत्नं कुर्मः। कोऽपि वा कापि वा अन्म्यूट् करोति वा? आं महोदय। वदतु इदानीं प्रत्येकस्यापि। क्षान्तिः इति चिन्तयामि स्त्रीलिङ्गशब्दः, प्रथमविभक्ति एकवचनं। समीचीनं। कवचेन इति कवचम् इति नपुंसकलिङ्ग, नपुंसकलिङ्ग तृतीयाविभक्ति एकवचनं। सम्यक्। अरिभिः इरिभिः अस्ति, इरिभिः एतद् इरिभिः अस्ति, अरिभिः कुर्मः, चिन्ता नास्ति। अस्तु, अरिभिः इति तृतीयाविभक्ति, अरिः इति पुल्लिङ्ग तृतीयाविभक्ति बहुवचनम् अस्ति, क्रोधः पुनः प्रथमा एकवचनम्, देहिना इति तृतीया एकवचनम् अस्ति, देहिन् शब्दस्य पुल्लिङ्गे
षष्ठी विभक्ति बहुवचन तद देहिनाम अच्छा देहिनाम आम आम सत्यम ज्ञाति ही पुनः चिंतयामि प्रथमा एकवचनम स्त्रीलिंग शब्द किम महोदय स्त्रीलिंग शब्द सह स्त्रीलिंग शब्द अनलेन इति पुंलिंग तृतीय बहु एकवचनम सुहृद सुहृद इति पुल्लिंग प्रथम भक्ति एक वचन एक वचनम दिव्यौषधि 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 किम सत्यम तरी तत् पुनः औषधि इति पुल्लिंग शय भक्ति बहुवचनम बहुवचनम फलम इति नपुंसकलिंग एकवचनम प्रथम विभक्ति सर्पैः तृतीय एकवचनम पुंलिंग शब्द दुर्जनाः बहुवचनम अस्ति पुंलिंगे प्रथम धनैः पुनः धनम इति नपुंसकलिंग शब्द तृतीय एकवचनम बुद्ध्यानु तद् बुद्ध्या वा तद् किञ्चित् व्यत्यासः अस्ति अहं दृष्ट्वा वदिष्यामि चिन्ता मास्तु अग्रे किं महोदय कुत्र अस्ति अच्छा एषः भिन्नः श्लोकः यद्यपि तत् ओ भिन्न क्षम्यतां मम किञ्चित् व्यत्यासः अभवत् अग्रे अनवद्या पुनः चिन्तयामि तृतीय वदिष्यामि तस्मिन् विषये पुनः वदिष्यामि गृहे गच्छतु व्रीडा इति स्त्रीलिङ्गे प्रथम एकवचनम् भूषणैः नपुंसकलिङ्ग तृतीय बहुवचनम् सम्यक् सुकविता प्रथम एकवचनम् स्त्रीलिङ्गे राज्येन राज्यम् इति नपुंसकलिङ्गे तृतीय एकवचनम् सम्यक् इदानीं मध्ये मध्ये बहूनि शब्दानि बहवः शब्दाः येषां रूपं समानमासीत् तेषां तु यथा पूर्वम् उक्तं तैः तानि सर्वाणि अपि अव्ययानि वा इदानीम् एकं क्षणं तद् बुद्ध्यानवद्या किञ्चिदिव पश्यामि धनैर्विद्यानवद्या इति धनैः विद्यानवद्या इति अस्तु इदानीं चेत् इति शब्दः अस्ति अत्र पश्यामश्चेत् चेत् कवचेन इति प्रथमं शब्दम् अस्ति अत्र प्रथमः शब्दः अस्ति तथैव चेद्दैहिनाम् इत्यस्ति पुनः अत्रापि चेद् इति शब्दस्य प्रयोगः कृतः तदनन्तरं किमस्ति अत्र पुनः अग्रे यदि इति शब्दस्य प्रयोगः कृतः अस्ति अत्रापि चेत् इति शब्दः वर्तते एव मम कर्सर् यत्र यत्र गच्छति तत्र द्रष्टुं शक्नुवन्ति अत्र अत्रापि पुनः यदि अस्ति इति शब्दः पुनः एवं यदि इति शब्दः यदि अस्ति चेत् तत्र तदव्ययम् इति चिन्तनीयं यत्र कुत्रापि वा भवतु ते शब्दाः अव्ययशब्दाः तानि अव्ययानि तथैव किम् इति शब्दः अस्ति अत्र पश्यामः वयं ते सर्वेपि किं किमु इति शब्दाः सर्वेपि पुनः सर्वनामशब्दाः यद्यपि ते प्रश्नार्थकाः शब्दाः किम् इति प्रश्नः भवति चेत् तेन किम् इति अस्मिन् अर्थे भवति अत्र क्रियापदं किमस्ति कोऽपि वक्तुं शक्नोति वा कति क्रियापदानि सन्ति अत्र कोऽपि अड्मिट् कृत्वा वदति वा अस्ति इति क्रियापदम् अस्ति सत्यं परन्तु अन्यत् किमपि अस्ति वा अन्यत् किमपि क्रियापदमस्ति वा नास्ति इति मन्ये तर्हि एतस्मिन् विषये किञ्चिदिव चिन्तयामश्चेत् तत्र अस्ति इति विहाय अन्यः नास्ति कोऽपि नास्ति किमपि क्रियापदमिति मन्ये परन्तु कविः किं करोति दिव्यौषधैः किं फलम् अस्ति इति पुनः तत्र वैशिष्ट्यं किमपि ददाति
अस्माभिः किञ्चिदिव ज्ञातव्यम्। इदानीं किञ्चिदिव अस्माकं चिन्तनार्थं किन्तु जानीमः इति कारणेन अत्र कति अक्षराणि अत्र प्रथमं के के सन्धयः सन्ति शान्तिश्चेत् कवचेन किं किमरभिः क्रोधोऽस्ति चेद्देहिनां चेद्देहिनाम् इति कः सन्धिः तत्र तद्विहाय व्रीडा चेत् किमु भूषणैः सुकविता यद्यस्ति यद्यस्ति इत्यत्र कः सन्धिः यदि अस्ति निरसन्धिः सम्यक् यदि अस्ति इति तत्र शब्दद्वयम् एवं सर्वत्र एतेषां शब्दान् प्रत्येकस्यापि एकं वाक्यं कर्तुं शक्यते यथा मया पूर्वम् उक्तम् अत्र यथा कृतमस्ति पश्यन्तु पूर्वं पूर्वस्मिन् श्लोके तथा कृतमासीत् विद्या नाम नरसिंहलोकमधिकं भवति विद्या प्रच्छन्नं गुप्तं धनं भवति विद्या भोगकरी भवति यशस्सुखकरी भवति विद्या गुरूणां गुरुः भवति इति यथा अस्माभिः चिन्तितं तथा अत्रापि पुनः विद्या बन्धुजनः विदेशगमने भवति विद्या विदेशगमने बन्धुजनः भवति तथा अत्रापि शान्तिः चेत् कवचेन किं क्रोधः अस्ति चेत् देहिनां देहिनां क्रोधः अस्ति चेत् अरिभिः किं ज्ञातिः चेत् अनलेन किं यदि सुहृत् दिव्यौषधैः किं फलमस्ति सुहृद् यदि सुहृद् अस्ति चेत् दिव्यौषधैः किं फलम् सर्पैः यदि सर्पैः भवति अथवा सर्पैः भूयते इति शब्दः भवति यदि सर्पैः किं सर्पैः इति दुर्जनाः यदि दुर्जनाः सन्ति किं सर्पैः सर्पैः किं धनैः विद्या अनवद्या विद्यया विद्या यदि धनैः किमु व्रीडा अस्ति चेत् भूषणैः किं सुकविता यदि अस्ति राज्येन किं भवति किम् अस्ति राज्येन किं किं भविष्यति इत्यस्मिन् अर्थे तत्र कवेः प्रश्नाः सन्ति एवं प्रत्येकस्यापि खण्डनं कृत्वा सम्यक्तया समीचीनतया पूर्णस्य श्लोकस्य अर्थावगमनं शक्यते अत्र के के शब्दाः प्रथमाविभक्तौ सन्ति इति दृष्ट्वा के के शब्दाः तृतीयाविभक्तौ सन्ति इति दृष्ट्वा तेन किम् इति प्रश्नः कवेः वर्तते अस्ति प्रथमं के के सन्ति प्रथमाविभक्तौ इति चिन्तयामः प्रथमं नाम क्षान्तिः द्वितीयं नाम क्रोधः तृतीयं ज्ञातिः तथैव सुहृत् अन्यः वक्तुं शक्नोति दुर्जनाः किं भवति विद्या व्रीडा सुकविता एवं शब्दानां विभागः कर्तुं शक्यते इदानीं तृतीयवचने तृतीयविभक्तौ किं किं सन्ति एके इति एकवारं चिन्तयन्तु कवचेन अरिभिः अनलेन अग्रे दिव्यौषधैः सर्पैः धनैः भूषणैः राज्येन इदानीं किञ्चिदिव विशिष्टमनु पश्यन्तु दिव्यौषधैः अभवत् किल एषः इदानीं किञ्चित् वर्णितः किमर्थमिति कोऽपि वक्तुं शक्नोति वा
किमर्थम् एतत् वर्णितं वर्णीकृतं स्त्रीलिङ्ग बहुवचनं स्त्रीलिङ्ग वा पुल्लिङ्गः किल राम हरिः इति शब्दः हरिः इकारान्तशब्दः इकारान्तशब्दः वा केवलम् अन्यः कोऽपि नास्ति वा शब्दः क्षान्तिः अपि आम् सत्यं सत्यम् अत्र किञ्चिदिव पश्यन्तु अहं किमपि लिखामि ज्ञातं वा किमपि क्षान्तिः चेत् कवचेन किम् अरिभिः चेत् देहिनामिति उत्तरं भवेत् देहिनामिति तत्र उत्तरं भवति अतः एतेन किम् एषः एषा अस्ति चेत् एतेन किम् इति सर्वत्रापि प्रश्नं प्रष्टुं शक्यते एषः एषा अस्ति चेत् एतेन किम् अवगतं वा इदानीं प्रश्नं प्रत्येकमपि स्थानं पृष्ट्वा गच्छामः क्षान्तिः अस्ति चेत् एतेन किम् एतेन इत्यत्र उत्तरं किं भवति कवचेन तथैव क्रोधः अस्ति चेत् अरिभिः किम् तत्र पुनः प्रश्नः विद्यते किमिति केषां देहिनां तत्र तर्हि देहिनां क्रोधः अस्ति चेत् देहिनां मनुष्याणां मध्ये मनुष्याणां यदि क्रोधः अस्ति चेत् शत्रुभिः किम् इति तत्र प्रश्नः तद्विहाय एतया अथवा एषा अस्ति चेत् अनलेन किम् ज्ञातिः अस्ति चेत् अनलेन किम् इति ये प्रत्येकस्यापि श्लोकस्य एवं क्रमेण वयं खण्डशः कृत्वा अवगन्तुं शक्नुमः एतस्य अभ्यासः किमर्थं कारयन्नस्मि इत्युक्ते अत्र सुलभः अस्ति श्लोकः तृतीयविभक्तिरस्ति प्रथमाविभक्तिः अस्ति केवलम् एकस्यैव शब्दस्य षष्टिविभक्तिरपि अस्ति एवं वयं प्रत्येकस्यापि श्लोकस्य अवगमनं कर्तुं प्रयत्नं कुर्मः इत्येव विश्वस्य एवं वदन्नस्मि इदानीम् अर्थावगमनात् पूर्वम् इदानीं तत्र अत्र कति अक्षराणि सन्ति कोऽपि वा वक्तुं शक्नोति चतुर्दश चतुर्दश सन्ति वा हा हा इतोपि अधिकमस्ति इति अहं चिन्तयामि क्रोधो क्रोधोऽस्ति चेत् देहि कति अस्ति कोऽपि पुनः वदति वा हा इदानीं क्षान्ति द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः इति भवति अत्र मया विंशतिः नास्ति इति नवदश एव स्यात् इति अहं मन्ये नवदश तत्र त्रयोदश अनन्तरं अस्तु वा इदानीम् एतस्य प्रस्तारं कोऽपि वदति वा किं किम् अस्ति अत्र इति क्षा इत्यत्र किं लघु वा गुरु वा गुरु महोदय गुरु भवति अग्रे क्षान्ति इति अस्ति लघु अस्ति लघु वा न तद् अनन्तरं संयुक्ताक्षरम् अस्ति इति कारणेन गुरु भवति अस्ति खलु अतः गुरु एव भवति किल आम् आमाम् अग्रे चे
गुरु गुरु अग्रे क लघु अमे लघु एवं निर्दिशामि इदानीं यू नास्ति अत्र मम समीपे इदानीं अतः अग्रे लघु न गुरु अग्रे गुरु चे इति गुरु चे इति गुरु तावदेव अग्रे न इति लघु लघु चे गुरु किल चे लघु गुरु अग्रे किम किम इति लघु लघु वा न न न चिन्तयामि लघु इति अन्यत् कोऽपि उत्तरमस्ति वा इति कस्यापि तत् गुरु भवति महोदय किमर्थम् अनुस्वारमस्ति सम्यक् सम्यक् अनुस्वारस्य प्रयोगे गुरु भवति अग्रे किं लघु लघु सम्यक् पुनः लघु एकं क्षणं किम् इति पुनः गुरु भवति एतस्य लघु भवति वा किम् इति आम् महोदय अग्रे लघु मा लघु लघु रि लघु रि लघु लघु पुनः भिः इति चिन्तयामि लघु एव परन्तु अन्यत् कस्यापि अनुस्वारस्य प्रयोगे विसर्गस्य प्रयोगे तथा दीर्घस्वराणां प्रयोगे संयुक्ताक्षराणां प्रयोगे एवं चतुर्षुषु स्थानेष्वपि सर्वदा किं भवेत् नाम गुरुः भवेत् अथवा अग्रे गुरु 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 अग्रे अग्रे लघु तत्र तत्र संयोगः अस्ति परन्तु परन्तु योग्यम् उत्तरम् अग्रे चेत् चेत् इति गुरु दे इति गुरु हि इति लघु गुरु लघु लघु एव गुरु अस्तु तर्हि इदानीम् अत्र पश्यामः कति गणाः सन्ति नवदश तस्यापि सन्देहः अस्ति वा एकं संशयम् अस्ति इदानीं न गुरु म लघु अल्वा नाम एकमेव पूर्णाक्षरं नास्ति किल म इति पूर्णाक्षरं नास्ति अतः समस्या एव नास्ति अस्माकम् ओके अस्तु महोदय अथवा अग्रे अन्यस्य उत्तरं किमपि आसीत् नवदशगणाः सन्ति वा अब्बा अहं चिन्तितवान् नवदश अक्षराणि सन्ति इति षड्गणाः भवन्ति इति अहं चिन्तितवान् क्षम्यतां महोदय अक्षराः सन्ति चिन्ता मास्तु अथवा इदानीम् अहं किं कुर्वन् अस्मि कोऽपि वदतु वक्तुं शक्नोति वा किं छन्दः इति प्रयत्नं कुर्वन् कोऽपि वा वक्तुं शक्नोति प्रस्तारः कुर्वन् अस्ति पश्यन्तु इदानीं किं कृतवान् अहम् अक्षरत्रयस्य एकस्य प्रत्येकं गणः अक्षरत्रयस्य एकैकम् एकत्र स्थापयन् अस्मि अत्र पश्यन्ति चेत् चिन्तयन्तु अत्र सर्व लघवः सन्ति सर्वत्रापि लघु सर्व सर्वं वर्तते अत्र गणे अत्र गुरुद्वयं लघुरेकम् अत्र गुरु लघु गुरु इत्यस्ति सत्यम् अत्र किमपि व्यत्यस्तः अभूत् अस्तु अत्र दर्शितुं किम् उद्दिष्टं नाम अत्र पश्यन्तु
एवं क्रमेण भिन्न भिन्न गणाः भवितुम् अर्हन्ति। एके नाम इदानीं चिन्तयामः आदि लघु इति कश्चन गणः अस्ति इति चिन्तयामः। आदि लघु गणः अस्ति, एतत् किं भवति तर्हि मध्य एतस्य मध्य लघु भवति, एतस्य अन्त्य लघु भवति, सत्यम् अवगतम्। इदानीम् एतत् किं भवति यः कोऽपि वा वक्तुं शक्नोति वा? एतत् किं भवति? आदिगुरु। आदिगुरु इति यः किं भवति? मध्यगुरु। मध्यगुरु अन्त्यगुरु। अन्त्यगुरु वा एतद् एवत् एतावदेव, इतोपि किमपि भवितुम् अर्हति वा? एतावदेव भवति वा, अन्यत् किमपि भवति वा? सर्वे त्रीणि अपि गुरु, त्रीणि अपि लघु, तथा भवितुमपि अर्हन्ति किल? एतत् सर्वगुरु तथैव एतत् सर्वलघु, एवम् अष्टगणाः भवितुम् अर्हन्ति। कन्नडभाषायां पूर्वं कदाचित्, पूर्वम् इत्युक्ते विंशतिवर्षेभ्यः पूर्वं, यदा अहं छात्रः हैस्कूल् मध्ये छात्रः आसं, तदा किमपि चित्रगीतमासीत्, चित्रस्य गीतम्, आदिलक्ष्मी गजलक्ष्मी विद्यालक्ष्मी ये विजयलक्ष्मी ये धैर्यलक्ष्मी इति किमपि अनन्तनाग लक्ष्मी इत्यनयोः, तदा अस्माकम् एतस्य कृते तदुक्तमासीत्, आदिलघु मध्यलघु अन्त्यलघु वे, आदिगुरु मध्यगुरु अन्त्यगुरु वे, सर्वगुरु सर्वलघु, किमपि किमपि गीतं गुरु कृत्वा एतत् सर्वमपि ज्ञातवन्तः वयम्। अशास्त्रीयम् इति यद्यपि भवति, परन्तु स्मरणार्थम् अत्यन्तं सुकरं भवति। इदानीम् एतस्य कृते गणानां नाम दत्तानि सन्ति। किं भवति नाम अष्टौ एव गणाः भवितुम् अर्हन्ति, प्रत्येकस्यापि नाम अस्ति, तेषां नामानि नाम एवं भवति, तेषां नामानि एकवारं यः कोऽपि वा या कापि वा मत्ताकं वदतु, अधिलघु यगणः, अस्तु वा, यगणः रगणः तगणः भगणः जगणः सगणः मगणः नगणः, एतत् बहु सुलभतया वक्तव्यं चेत् यरतभजसमना इति भवति तत्र, आदिलघु मध्यलघु अन्त्यलघु, मध्यगुरु आदिगुरु मध्यगुरु अन्त्यगुरु, तथैव सर्वगुरु सर्वलघु इत्यस्य क्रमं वयं किमिति वदामः, य र त भ ज स म न इत्येव भवति अस्य, अवगतमिति मन्ये, किञ्चिदिव सत्यम्। एतत् संस्कृतभाषायाम् अत्यन्तं स्वारस्यमस्ति इति कारणेन अहम् एतद् बहु विलम्बेन बहु सुखेन कुर्वन्नस्मि, भवन्तः अपि किमपि सुखेन ओ किमपि किमपि विशिष्टं चलति इति प्रायः मत्वा शृण्वन्तः सन्ति इति मन्ये। इदानीम् एतस्य किं भवति, कः गणः एतस्य? रगणः कः गणः? मगणः अग्रे एतस्य कः गणः?
सगण स वा अन्त्य लघु अग्रे चेतसि किं जगण एतस्य न गण न गणः न गणः मा गणः मा गणः नः आदि गुरु यगण आदि आदि हाँ यगण यगण अस्तु अत्र मा सज न मय इति एतस्य सूत्रस्य गणानां नाम एतस्य गुरु गुरु इत्येव भवति वा केवलम् एवं मसाज नामय इति अत्र रूपाणि भवन्ति अस्तु क्वचेन किम् अस्तु किम् अरिभिः श्लोकः सम्यगस्ति इति मन्ये तत्र उट्टङ्कितं यद्यस्ति तत् समीचीनमस्ति इति मन्ये तत्र व्यत्यासः गच्छति चेत् पुनः छन्दसां व्यत्यासः जायते मसाज नामय अस्तु वा इदानीं प्रत्येकस्यापि छन्दसां प्रत्येकमपि छन्दसाम् एकैकं नाम दत्तमस्ति संस्कृतस्य सामान्यतः वयं जानीमः त्रिष्टुप् इति एकः छन्दस् अस्ति एकं छन्दस् अस्ति तथैव अनुष्टुप् इत्यस्ति इन्द्रवज्र उपेन्द्रवज्र इत्यपि अस्ति तथैव जगति छन्दसि जगति इत्यस्ति बृहति इत्यस्ति गायत्री मालिनी वसन्ततिलका इत्यस्ति तस्य कालिदासस्य मेघदूतस्य मन्दाक्रान्ता इति सम्यक्तया उक्तम् एका छन्दस् अस्ति तथैव सूर्याश्रयमसजास्ततास्सगुरवः शार्दूलविक्रीडितमिति शार्दूलविक्रीडितस्य नियमः एषः अतः एतेषां सर्वेषामपि सृग्धरा इति अस्ति सो तत्र किमिति मारभनाय किमिति सृग्भ्रैर्यानां त्रयेण त्रिमिनियतियुता सृग्धरा कीर्तितेयम् इति एतानि बहूनि छन्दसानि सन्ति तावत् अतः अस्माभिः प्रत्येकस्यापि यावच्छक्यं तदस्ति कथमस्ति इति सर्वमपि अस्माभिः चिन्तनीयं चिन्तयित्वा विचिन्त्य वा कस्य किं छन्दः इति अस्माभिः ज्ञातव्यम् प्रत्येकमपि अहम् अत्र एतद् भवति अत्र एवं भविष्यति इति न वदिष्यामि परन्तु अग्रे कदाचित् व्याकरणेन साकं यथा वयम् अद्य उक्तवन्तः क्षान्तिः स्त्रीलिङ्गप्रथमाभक्ति एकवचनं कवचने नपुंसकलिङ्गप्रथमाभक्ति एकवचनम् इति यथा उक्तं तथा अग्रिमेषु दिवसेषु इदानीम् अद्य गुरुवासर अस्य सप्ताहस्य पाठः समाप्तः अग्रिमकक्षायाम् एतस्य श्लोकस्य विवरणानन्तरम् अग्रिमं श्लोकं यद्वर्तते वयं पश्यामश्चेत् अग्रिमं श्लोकमस्ति अग्रिमः श्लोकः अस्ति दाक्षिण्यं स्वजने दया परिजने शाक्यं तथा दुर्जने इत्यस्ति एतस्य प्रस्तारमपि विलिख्य कश्चन एकः कश्चन तस्य व्याकरणरूपाणि वदति अपरः वा अपरा वा कापि वा कथञ्चिद् वा तत्र यदि सन्धयः सन्ति चेत् तद्वदति तृतीयः कश्चन तत्र एतेषां वाक्यानि पुनः रचयति अस्तु वा चतुर्थः अथवा चतुर्थी काचित् किं कुर्यान्नाम एतस्य एतस्मिन् श्लोके ये अयं इदं छन्दः अस्ति अत्र नियमाः एवं भविष्यन्ति इति वक्तव्यम् इति नाम न वदामश्चेत् चिन्ता नास्ति परन्तु प्रस्तारं तु अवश्यं वदामः एवं क्रमेण अस्माकमत्र भागः भवति कक्षायाम् इति अहं वदिष्यामि इति अहं चिन्तयामि एतद् सुकरं भवति इति एतस्य सामान्य अर्थः अस्ति चेत् क्षान्तिः नाम क्षमा क्षमा अस्ति चेत् कवचेन किं वा प्रयोजनम् केनापि रक्षणं प्राप्तुमेव किल अस्माकं कवचस्य आवश्यकता वयं तेभ्यः क्षमां दद्मः क्षमां कः दातुं शक्यते केन दातुं शक्यते कः दातुं शक्नोति इत्यत्र यस्य बलमस्ति स एव क्षमां दातुमर्हति यस्य शक्तिरस्ति
केवलं सः एव क्षमां दातुं अर्हति अन्यः न शक्तिः नास्ति यतः क्षमां दत्तवान् इति न भवति अतः कवचम् अस्ति चेत् तेन रक्षितुं शक्यते क्षमा अस्ति चेत् कवचस्य आवश्यकता एव न वर्तते प्रथमं पुरुषाणां अथवा जनानां देहिनां क्रोधः अस्ति चेत् अरिभिः किमपि प्रयोजनमेव नास्ति अरयः नाम शत्रुवः शत्रुः किं करोति सर्वदा बाधां दधाति अत्रापि पुनः यदि अस्माकं शरीरे मनसि वा क्रोधः अस्ति चेत् शत्रूणाम् आवश्यकता एव नास्ति यतोहि कोपः एव अस्माकं अरीरूपेण तिष्ठति अस्माकं शरीरे ज्ञातिः इत्युक्ते बन्धुः अस्ति चेत् किम् एतस्य वह्निनः इत्युक्ते अग्नेः आवश्यकता न भवति स एव सर्वदा अग्निरिव ज्वलति इदानीम् अस्माकं मनसि प्रश्नः भवेत् अस्माकं बान्धवाः अत्रैव सन्ति किल वयं तथा व्यवहारं न कुर्मः किल इति सामान्येषु जनेषु तथा भविष्यति वयं तु विशिष्टाः स्मः किल यदि वयमपि तथैव चिन्तयामश्चेत् वयं विशिष्टाः भवितुं प्रयत्नं कुर्मः मम अग्रजस्य गृहे किमभूत् जानाति वा मम अनुजस्य गृहे किमभूत् जानाति वा मम अनुजायाः गृहे सर्वमपि एवं सर्वमपि अभूत् इति ते सर्वदा यदि श्रेष्ठं किमपि अथ सुष्ठु किमपि भवति चेत् तेन तज्ज्वलन्ति ते असूयया तेषां कृते किमपि कष्टमापतितं चेत् तेषां कृते साहाय्यं दानसन्दर्भे दानस्थाने वयं हा ते सम्यक्तया तदा कृतवन्तः इदानीम् अनुभवन्तु नाम तेषामेव कष्टम् इति वयं तथा चिन्तयामः अतः तथा चिन्तनं न कुर्मः वयं परन्तु कविः तद्वदति यदि अस्ति चेत् तद् परिष्कारं कुर्मः यदि नास्ति चेत् चिन्ता मास्तु अग्रिमः यदि सुहृत् यदि मित्रमस्ति चेत् संस्कृतभाषायां मित्रमिति शब्दः नपुंसकलिङ्गशब्दः किमर्थं नपुंसके अस्ति इति पृच्छामश्चेत् चिन्तयन्तु आङ्ग्लभाषायाम् अपि फ्रेण्ड् इति यत् शब्दः अस्ति तद् सः शब्दस्तु नपुंसकलिङ्गे एव अस्ति अथ तस्य लिङ्गः नास्ति अरे कथं वदति एवं नैव किल इति वक्तुं शक्नुवन्ति भवन्तः परन्तु चिन्तयन्तु यदि मम अहं तु पुरुषः अस्मि मम फ्रेण्ड् अस्ति इति अहं कथयामि चेत् सर्वेपि चिन्तयन्ति किमिति सः पुरुषः एव स्यात् इति यदि सः पुरुषः नास्ति मम फ्रेण्ड् अस्ति इत्युक्ते अहं किं वदामि मम गर्ल् फ्रेण्ड् इति वदामि कुतः गर्ल् फ्रेण्ड् इति वक्तव्यं फ्रेण्ड् इत्युक्ते फ्रेण्ड् एव किल तद् अस्माकम् अवगमनं केवलं गणेशः मै फ्रेण्ड् गणेशः इस् मै फ्रेण्ड् इति आङ्ग्ले कथयामश्चेत् गणेशः इति पुल्लिङ्गः इति वयं जानीमः मम गृहं प्रति कापि सान्ड्रा इति जर्मनीदेशस्था काचित् कदा तदा बालिका बालिका नाम कुमारी तथा तरुणी आगच्छति स्म पाठार्थं संस्कृतपाठार्थं तस्यै वदनसन्दर्भे अहं गणेशस्य चित्रं दर्शयित्वा अहम् उक्तवान् सः गणेशः इति सः झटिति प्रश्नं पृष्टवती वा वाट् इस् देट् इति तस्याः महत् आश्चर्यं यतोहि सः पुरुषः इति वयं जानीमः सः किं पश्यति नाम किमपि गजस्य किमपि अस्ति इति तस्याः चित्रं मनसि परन्तु अस्माकं किमस्ति सः पुरुषः अस्ति सः जनः अस्ति सः देवः अस्ति इति अस्माकं तथैव अहम् उक्तवान् सा सरस्वती इति उक्तवान् सा किं पृष्टवती वाट् इस् देट् इति पृष्टवती यतोहि सरस्वती इति शिलिङ्ग इति अहं जानामि विशिष्टं किमपि पश्यन्तु यः कोऽपि वा या कापि वा कमले उपवेष्टुं शक्नुवन्ति वा उपवेष्टुं शक्नोति वा अस्माकं देवदेवताः सर्वाः अपि किं धरन्ति हस्ते आयुधं कमपि तथा दृष्टवन्तः वा जीवने सर्वदा सः आयुधं धरति इति भवति वा गजचर्माम्बरधारी शङ्करः अस्ति कदाचित् अस्माकं तादृशम् अम्बरं भवति वा कदाचित् न किल परन्तु ते सर्वेपि विशिष्टाः इति तेन कारणेनैव उच्यन्ते अस्माभिः अत्र पुनः चिन्तनीयं चेत् सुहृत् इति यः शब्दः अस्ति सः सर्वदा नपुंसकलिङ्गः संस्कृतभाषायां
अतः यदि सुहृद् अस्ति चेत् दिव्यौषधैः किमपि फलं नास्ति, स एव दिव्यौषधवत् कार्यं करोति इति। तत्र यदि सर्प दुर्जनाः भवन्ति चेत् सर्पाणाम् आवश्यकता एव न भवति, यदा कदापि ते आगत्य ते अस्मान् दंशयित्वा गच्छन्ति। तथैव तथैव यदि निरन्तरतया या प्रवहति तादृशी विद्या अस्ति चेत् धनैः किमपि प्रयोजनं नास्ति अस्माकं। विद्या एव प्रधानं, विद्यानाम् अनरस्य रूपमधिकं वयं जानीमः एव। मनुष्याणां श्रेष्ठं भूषणं नाम व्रीडा, व्रीडा नाम लज्जा। वेदेष्वेव उक्तमस्ति, ह्रियादेयं श्रियादेयं संविदादेयं। तत्र ह्रिया इत्युक्ते व्रीडया, व्रीडया नाम सङ्कोचः। अहं किमपि ददत्तस्मि इति चिन्तयन् न चिन्तयन्नस्मि, अहं यज्जानामि केवलं तद्वदन्नस्मि। यदि किमपि अत्र परिष्कारः चेत् कृपया सूचयन्तु इति। तथा व्रीडा भवति चेत् तद्विहाय अन्यस्य भूषणस्य आवश्यकता एव नास्ति। अन्तिमं सः कविः अयं कविः कथयति, तस्य कृते काव्यं नाम कियत् सुखं ददति स्म इत्युक्ते, सुकविता अस्ति चेत् राज्येन तस्य प्रशासनेन किं वा तत्र सुखम्। सुकविता अस्ति चेत् आह् अत्यन्तम् अत्यद्भुतमस्ति इति उक्त्वा विरमामः, तावत् सुखेन तिष्ठामः, तदेव अलं भवति अस्माकम्। अतः सुकविता एव अलं भवति, राज्येन किमपि उपयोगः नास्ति इति अत्र कवेः भावः। एवम् अस्माकं चिन्तनं चित्तं सर्वदा स्थितं भवतु सुकवितायाम्। एवं सुगुणैः इति उक्त्वा अद्यतनीं कक्षां समापयामि। यदि यस्य कस्यापि वा सन्देहः कृपया प्रष्टुमर्हन्ति, नो चेत् कक्षायाः विरमामः। किञ्चिदिव अधिकः समयः स्वीकृतः मया, कृपया क्षम्यताम्। यस्य कस्यापि वा सन्देहः अस्ति वा? अस्तु, नास्ति इति मन्ये। तर्हि शान्तिमन्त्रं वदामः।